अरुणाचलेश्वर स्तोत्रम्। काश्यां मुक्तिर्मरणादरुणाख्यस्या च चलस्य तु स्मरणात् अरुणाचलेशसंज्ञं तेजोलिङ्गं स्मरेत्तदा मरणात्। दिग्वेह सम्भूय धुनि पिनाकिनी विद्वेव रौद्रीः तनुः पिनाकिनी द्विधा तनोरुत्तरतोऽपि चैको यस्याः प्रवाह लोकः प्रावोत्तरा तत्र पिनाकिनीया स्वतीरगान् सम्भस तान् पुनानि अस्याः परो दक्षिणतः प्रवाहो नानानदीयुक् प्रभवाः सेयं लोकस्तुतायाम्य पिनाकिनीति स्वयं हि या सागरमाविवेश मनाक् साधनार्थिं विना पापहन्त्रीं पुनानपि नानाजनाद्यादिहन्त्रीम् अनायासतो या पिनाक्याप्तिदात्री पुनात्वं हंसो न पिनाकिन्यवित्री अरुणाचलतः काञ्चया अपि दक्षिणादिकिस्ताः चिदम्बरस्य कावेर्या अप्युदग्या पुनातु मां यादिमासवसाच्चेत्यां कृतक्षौरस्य मेल्पका स्वापनाय छनाद्वद्दा स्वाद्दा सेव्या पिनाकिनी।